गुड मॉर्निंग बच्चों, मैं आप सभी को इस वर्ष का वार्षिक परीक्षा का हल बता रही हूँ। अव्ययीभाव समासस्य उदाहरणम् अस्ति प्रत्येकम्। नीलोत्पलं पदे कर्मधारय समासः अस्ति। देवपूजा पदस्य समास विग्रहः देवस्य पूजा इति अस्ति। नद्यावेगः पदे यण् स्वर संधिः अस्ति। नदी आवेगः, इसमें ई को य हो गया है। दिगंबरः पदस्य संधि विच्छेदः दिक् अंबरः इति अस्ति। विसर्ग संधेः उदाहरणम् अस्ति मनोरथः, मनः रथः। प्रदत्त शब्दैः रिक्तस्थानपूर्तिं कुरुत। प्रभवति पदे प्र उपसर्गः अस्ति। दुर्लभः इत्यस्मिन् पदे दुर् उपसर्गः अस्ति। निर् उपसर्गयुक्तः पदः अस्ति निर्गच्छति। भजिष्यति पदे भज धातुः अस्ति। यजतु पदे यजतु यजताम यजन्तु इति लोट् लकारः अस्ति। अशोभे पदे उत्तमः पुरुषः अस्ति। युग्ममेलनं कुरुत। परितः अव्ययपदम् अस्ति। आनीय ल्यप् प्रत्ययः अस्ति। पठित्वा कत्वा प्रत्ययः अस्ति। प्रष्टुं ये तुमन् प्रत्यय है, तुमन् प्रत्ययः अस्ति। पठामि एकवचनं धातुरूपम् अस्ति। यथाशक्तिः यथा अव्ययपदम् अस्ति। अचिरं गृहं गच्छ वाक्ये अचिरम् अव्ययपदम् अस्ति। एकपदेन उत्तरं लिखत। करिपदस्य पर्यायपदं गजः अस्ति। करि का अर्थ होता है हस्ती, गजः हाथी। क्रमेलिकः पदस्य पर्यायपदम् उष्ट्रः अस्ति। उष्ट्रः अर्थात् ऊंट। सत्यं पदस्य विलोम पदम् अस्ति असत्यम्। आसक्तं पदस्य विलोम पदम् अस्ति अनासक्तम्, जो किसी में आसक्त नहीं है। रघुवंशिनः अन्ते केन तनुं त्यजन्ति। तनुं शरीरम्, इसका उत्तर होगा रघुवंशिनः अन्ते योगेन तनुं त्यजन्ति। कः तुरीयाश्रम सेवी अस्ति। उत्तरः सन्यासी तुरीयाश्रम सेवी अस्ति। कः वह्नौ प्रवेशं निश्चितवान्। किसने वह्नि में प्रवेश करने का निश्चय किया है। उत्तरः मुञ्जः। मुञ्जः वह्नौ प्रवेशं निश्चितवान्। शुद्ध वाक्यानां समक्षम् आम्, अशुद्ध वाक्यानां समक्षं न इति लिखत। कठोरैः भाषणैः इत्यत्र कठोरैः विशेषण पदम् अस्ति। कठोरैः यह विशेषण है आम। कपटी सन्यासिन इत्यत्र कपटी विशेष्य पदम् अस्ति। इसमें सन्यासिन यह विशेष्य पद है और कपटी यह विशेषण है, तो यह न होगा। माननीयः दिलीपः इत्यत्र दिलीपः विशेषण पदम् अस्ति। यह भी न होगा। इसमें माननीयः यह विशेषण है और दिलीपः विशेष्य है। ज्योतिः शास्त्र पारंगत पंडितः इत्यत्र पंडितं विशेष्य पदम् अस्ति। पंडितः यह विशेष्य पद है, आम होगा। स्वाहा योगे चतुर्थी विभक्तिः भवति। अलम स्वस्ति स्वाहा स्वधा योगे चतुर्थी विभक्ति अस्ति। ये भी सही है, इसमें भी आम होगा। अपादान कारके सप्तमी विभक्ति भवति। अपादान कारक में पंचमी होती है, सप्तमी नहीं होती है, इसमें न होगा। इसके बाद में प्रश्न 6 से एक वाक्य के उत्तर हैं। कस्याः रक्षार्थं पत्न्याः सहयोगः अनिवार्यः अस्ति। लक्ष्म्याः रक्षार्थं पत्न्याः सहयोगः अनिवार्यः अस्ति। आचार्यस्य कीदृशानि कर्माणि सेवितव्यानि। आचार्यस्य
यानि अनवद्यानि कर्माणि तानि सेवितव्यानि। कैकेय्याः भर्ता केन समः आसीत्? कैकेय्याः भर्ता शक्र समः आसीत्। कैकेयी के पति इंद्र के समान थे। रामस्य अभिषेकः कथं निवृत्तः? रामस्य अभिषेकः कैकेय्याः वचनात् निवृत्तः। राम का अभिषेक कैकेयी के वचन से रुक गया था। कः प्रियः अपि त्याज्यः? दुष्टः प्रियः अपि त्याज्यः। प्रिय होने पर भी दुष्ट को त्याग देना चाहिए। कः कम कठोर भाषणैः तिरस्करोति? दौवारिकः सन्यासिनं कठोर भाषणैः तिरस्करोति। दौवारिक द्वारपाल सन्यासी को कठोर भाषण से तिरस्कार कर रहा था। मुञ्जः कापालिकं किम् उक्तवान्? मुञ्जः कापालिकम् उक्तवान्, हे योगीन्द्र, महापापिनो मया हतस्य पुत्रस्य प्राणदानेन मां रक्षेति। हल्दी घाटी के श्याम स्थली अस्ति। हल्दी घाटी चकितचेतक चंक्रमाणां कुटिलकुन्तपराक्रमाणां अमराणां प्रियतमा स्थली नरपामराणां भयकरी स्थली अस्ति। अज्ञान विमोहिता जनाः किं विचारयन्ति? अज्ञान विमोहिताः जनाः विचारयन्ति यत् आढ्यः अभिजनवान् अस्मि। मया सदृश अन्यः कः अस्ति? व्याकरणं किं कथ्यते? शब्दानाम् अन्वाख्यानं व्याकरणं कथ्यते। अन्वाख्यान अर्थात उनकी व्याख्या, शब्दों की व्युत्पत्ति आदि जो बताता है वह व्याकरण है। प्रश्नपत्रे समागतान् श्लोकान् विहाय स्वपाठ्यपुस्तकात् एकं सुभाषित श्लोकं लिखत। अधोलिखितेषु द्वयोः वाक्योः रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुत। सः प्रजानामेव पुत्यर्थं बलिम् अग्रहीत। तो सः का कह हो जाएगा? कह प्रजानामेव पुत्यर्थं बलिम् अग्रहीत। महाराज शिववीरस्य आज्ञां वयं शिरसा वहामः। महाराज शिववीरस्य में रेखांकित है, तो कस्य आज्ञां वयं शिरसा वहामः। असुतः अपि प्रियतमा स्थली। इसमें असुतः की जगह कस्मात् हो जाएगा। कस्मात् अपि प्रियतमा स्थली। अगला प्रश्न है, कः कं प्रति कथयति इति लिखत। त्वं तु केवलं विद्याध्ययने एव रता। कुण्डला कथयति, मदालसां प्रति कथयति। एकस्य अपराधेन सर्वा जातिः दण्ड्या इति विचित्रो न्यायः तव सख्याः। ऋतध्वजः कथयति, कं प्रति? कुण्डलां प्रति कथयति। रोदितव्ये काले सौमित्रिणा धनुर्गृहीतम्। सीता कथयति, रामं प्रति कथयति। सीता रामं प्रति कथयति। वासवदत्ता कस्य कवेः उत्कृष्टः गद्यरचना अस्ति? अस्य ग्रन्थस्य नायिका का अस्ति? वासवदत्ता सुबन्धुकवेः उत्कृष्टः गद्यरचना अस्ति। अस्य ग्रन्थस्य नायिका वासवदत्ता अस्ति। इसकी नायिका वासवदत्ता है और इसके लेखक का नाम है सुबन्धु। मुद्रा राक्षसं कस्य रचना अस्ति? अस्मिन् कति अंकाः सन्ति? मुद्रा राक्षस ये नाटक है। मुद्रा राक्षसं विशाखदत्तस्य रचना अस्ति। अस्मिन् नाटके 7 अंकाः सन्ति। बहुत ही सुंदर नाटक है। नलचम्पूः कस्य रचना अस्ति? अस्मिन् काव्ये कति उच्छ्वासाः सन्ति? नलचम्पूः त्रिविक्रमभट्टस्य रचना अस्ति।
अस्मिन् काव्ये सप्त उच्छ्वासाः सन्ति। ये एक चंपू काव्य है, नल चंपू नाम से ही समझ में आ रहा है। रघुवंशीय महाकाव्यम कस्य रचना अस्ति? अस्मिन् कति सर्गाः सन्ति? रघुवंशीय महाकाव्यम महाकवि कालिदासस्य रचना अस्ति। अस्मिन् महाकाव्ये 29 सर्गाः सन्ति। इसके बाद में प्रश्न 16, 17 और 18 में गद्यांश, पद्यांश और नाट्यांश को पढ़ करके प्रश्नों के उत्तर लिखने हैं। ये मैंने प्रश्नों के उत्तर लिख लिए हैं। आप सभी प्रश्नों को अच्छी तरह से देख लीजिए। प्रश्न 19 रिक्त स्थान पूर्तिं कुरुत। यान्य अनवद्यानि कर्माणि तानि सेवितव्यानि। पुरा सिन्धुलः नाम राजा आसीत्। सः चिरं प्रजा पर्यपालयत्। वृद्धावस्थायां तस्य एकः पुत्रः अभवत्। एषा वेदोपनिषत्। प्रश्न 20 अपठित गद्यांशम पठित्वा चतुर्णाम प्रश्नानाम उत्तराणि लिखत। 4 प्रश्नों के उत्तर लिखने हैं किसी भी। कुल 6 प्रश्न हैं। प्रश्न 21 स्वस्य प्राचार्यस्य कृते अवकाशार्थम् एकम् आवेदनपत्रं लिखत अथवा मित्रं प्रति एकं पत्रं लिखत। प्रश्न 21 प्रदत्तैः शब्दैः अनुच्छेदलेखनं कुरुत। संवृत्ते किञ्चिदन्धकारे भुशुण्डीं स्कन्धे निधाय निपुणं निरीक्षमाणः आगत प्रत्यागतं च विदधानः प्रतापदुर्गदौवारिकः कस्यापि पादक्षेपध्वनिनाम् अश्रोषित्। ततः स्थिरीभूय पुरतः पश्यन् सत्यपि दीपप्रकाशे कमप्य अनवलोकयन् गम्भीरस्वरेणैवम् अवादीत् कः कोऽत्र भोः कः कोऽत्र भोः इति। अथवा का अनुच्छेद
भोजविषयिणीम् इमां भविष्यवाणीं निशम्य मुञ्जो विच्छाय वदनो अभूत्। ततो राजा ब्राह्मणं सम्प्रेष्य निशीथे शयनम् आसाद्य व्यचिन्तयत्, यदि राजलक्ष्मीः भोजकुमारं गमिष्यति तदाहं जीवन्नपि मृतः। ततश्च अभुक्त एव सः एकाकी किमपि चिन्तयित्वा बङ्गदेशाधीश्वरं वत्सराजं समाकारितवान्। वत्सराजश्च रारानगरीं सम्प्राप्य राजानं प्रणिपत्योपविष्टः। प्रश्न 23 में किसी कवि का परिचय लिखना है। एकस्य कवेः परिचयं लिखत बाणभट्टः कालिदासः भारविः भवभूतिः। ये 4 अंक का है। जयतु संस्कृतं जयतु भारतम्, वंदे भारत मातरम।